श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ श्रद्धयाग्निः समिद्यते श्रद्धया विन्दते हविः श्रद्धां भगस्य मूर्धनि वचसा वेदयामसि प्रियग्श्रद्धे ददतः प्रियग्श्रद्धेति दासतः प्रियं भोजेषु यज्वसु इदं मौदितं कृति यथा देवा असुरेषु श्रद्धामुग्रेषु चक्रिरे एवं भोजेषु यज्वसु अस्माकमुदितं कृति श्रद्धा देवा यजमानाः वायुगोपा उपासते श्रद्धागुं हृदयया कूत्य श्रद्धया हूयते हविः श्रद्धां प्रातर्हवामहे श्रद्धां मध्यन्दिनं परि श्रद्धागुं सूर्यस्य निमृचि श्रद्धे श्रद्धापये हमा श्रद्धां देवा न दिवस्ते श्रद्धा विश्वमिदं जगत् श्रद्धां कामस्य मातरम् हविषा वर्धयामसि। ॐ शान्तिः शान्तिः शान्तिः।